वर्गस्य स्वर्गधाम्नामपि दनुजनुषां विग्रहं निग्रहीतुं दातुं सद्यो बलानां श्रियमतिशेनीं पत्रभङ्गानुवृत्या योक्तुं देदीप्यतेया युगपदपि पुरोभूतिमय्या प्रकृत्या सा वो नुद्याद विद्यां द्युतिरमृतरसस्यन्दिनीं स्यान्दनाङ्गी दाहं दाहं सपत्नान् समरभुवि लसद्भस्मना वर्त्मनायान् क्रव्यादप्रेतभूताद्यभिलषितपुषा प्रीतकापालिकेन कङ्कालैः कालधौतं गिरिमिव कुरुते यः स्वकीर्तेर्वहर्तुम् घृष्टिः सान्दृष्टिकं वः सकलमुपनयत्वायुधाग्रेसरस्य दग्धानां दानवानां सभसितनिचयः अस्तिभिः सर्वशुभ्राम् पृथ्वीं कृत्वापि भूयो नवरुधिरजरी कौतुकं कौणपेभ्यः कुर्वाणं बाष्पपूरैः कुचतटखुसृणक्षालनैस्तद्युधूनां पापं पापाच्यमानं शमयतु भवतामस्त्रराजस्य तेजः मागान्मोषं ललाटानलैति मदनद्वेषिणा ध्यायतेव स्रष्ट्रा प्रोन्निद्रवासाम्बुजदलपटलप्लोषमुत्पश्यतेव वज्राग्निर्मास्मनाशं व्रजदिति चकितेनेव शक्रेण बद्धैः स्तोत्रैरस्त्रैस्वरस्यद्यतु दुरितशतं द्योत्यमानाद्युतिर्वः इति ज्वालावर्णनं प्रथमं सुदर्शनमहाज्वाला कोटिसूर्यसमप्रभा अज्ञानान्धस्य मे देवा विष्णोर्मार्गं प्रदर्शय। अथ नेमिवर्णनं द्वितीयं शस्त्रास्त्रं शात्रवाणां शलभकुलमिव ज्वालया लेलिहाना घोषस्वैक्षोभयन्ती विघटितभगवद्योगनिद्रान् समुद्रान् व्यूढोरः प्रौढचारत्रुटितपटुरटत्कीकसक्षुण्णदैत्या नेमिः सौदर्शिनी वः श्रियमतिशयनीं दाशतादाशताब्दम् धाराचक्रस्य तारा गणविततिद्योतितत्युप्रचारा पारावाराम्बुपूरक्वधनपिशुनितोत्तालपातालयात्रा गोत्राद्रिस्फोटशब्दप्रकटितवसुधामण्डली चण्डयाना पन्थानं वः प्रदिश्यात् प्रशमनकुशला पाप्मनामात्मनीनम् यात्रा यात्रातलोका प्रकटितवरुणत्रा समुद्रे समुद्रे सत्त्वा सत्त्वा सहोष्माकृतसगरुदगस्पन्ददाना ददाना हानिं हानिन्दितीनां जगति परिषदां दानवीनां नवीनां चक्रे चक्रे शनेमिषमुपहरतु सा स्वप्रभावप्रभावः यत्रा मित्रान्दिधक्षौ प्रविशति बलिनो धाम निस्सीमधाम्नि ग्रस्तापस्तापशीर्णैः प्रगुणितसिकतो मौक्तिकैः शौक्तिकेयैः राशिर्वारामपारां प्रकटयति पुनर्वैरिदाराश्रुपूरैः वृद्धिं निर्याति निर्यापयतु स दुरितान्यस्त्रराजप्रधिर्वः कक्ष्यातौल्येन कद्रूतनयफणिमणीन् कल्यदीपस्य युञ्जन् पातालान्तः प्रपाति निखिलमपि तमः स्वेन धाम्ना निगिर्य दैतेयप्रेयसीनां ममते हृदि हतप्रेयसां भूयसायः चक्राग्रीयाग्रदेशो दहतु विलसितं बह्वसावां हसां वः कृष्णाम्भोदस्य भूषा कृतनयननयव्याहतिर्भार्गवस्य प्राप्ता मा वेदयन्ती प्रतिभटसुदृशामुद्भटां बाष्पवृष्टिम् निष्टप्ताष्टापदश्रीसममरचमू गर्जितैरुज्जिहाना कीर्तिं वः केतकीभिः प्रधयतु सदृशीं चञ्चला चक्रधारा।